सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमस्ते। हरिः ॐ। देवीं वादवेणं तदेवास्तं विश्वरूपा पशवो वदन्ति स्थाणो मन्देशमुद्धं दहाना धेनुद्वागस्मान्नपृष्ठदैत अगं मुहूर्तस्य मुहूर्तो सूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः। ॐ ह्रीं सर्वेभ्यो महाजनेभ्यो नमः। ॐ गणानाहं त्वा गणपतिं भवामहे कविं कवीनापमस्तपस्तपं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोदविस्सेदस्सादनम्। ॐ श्रीमात्परेशनाथोत्सव्यच्युतस्ते स्वाञ्चाहग्नेतनुभं विप्रग गोविद्युस्तमैगौणचित्तं तवेन्द्रं वासनो वैश्विन्द्रो गृह्यमातगन्ताम्। ॐ गोविद्युस्तमैगौणचित्तं तवेन्द्रविस्तौरसुरञ्चरेमः नाकस्तपुस्तपुषं वासविष्णुं लोकिं कात्यागनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णस्तस्यां चन्द्रां हिरण्मयं जातवेदो लक्ष्मीं मणपगामिनीं। ॐ मावहजातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देघं गावश्वं पुरुषाणहम् अश्वपूर्वां नतमद्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपमहे श्रीर्मा देवृद्धितां कांसोऽस्मृतं हिरण्यप्राकारं श्रियं वासयमे कुले आर्द्रां पुष्करणीं वृष्टिं पिङ्गलां पद्ममालिनीं। ॐ सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोपमावह तां महावहं यस्यां कुटुम्बिनीं सरजां वन्दे मुकुन्दप्रियां। वेदः तनः परशुदर्भान् विश्वानावेव सन्धुं दरसात्तग्निः तामग्निमन्नां तपसाद्बलन्तीं वैरोचनीं गरञ्चरेमः नागस्तपुस्तकसम्भाषमिष्टिं लोकहिमादगन्ताम्। ॐ जातवेदसे सुनवामसोमगानः परशुदर्भान् विश्वक्षामग्निमन्नां तपसाद्बलन्तीं वैरोचनीं कर्मफले सुदुष्टाहं दुर्गां देवीगं शरणमहं प्रपद्ये सुतरस्तरसे नमः। अग्ने त्वं पारगिणान्वोऽस्मान् स्वस्तिकृतिकमहानिष्टं विष्णोदसरङ्करेमः नागस्त्रविष्टसंवासमैष्टं लोकहिमातगन्तां पात्यागनागविद्महे कन्याकुमार धीमहि तन्नो दुर्गिः प्रचोदयात्। माप्यागस्वदमेव ते विश्वतः क्षीरसमुद्राकनिकं श्रीरङ्गदामेश्वरीं लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धिवो ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरितां वन्दे मुकुन्दप्रियाम्। ॐ महाशक्तिस्वरूपिणिमः ॐ मातास्वरूपिणः सर्वमन्त्रात्मिकामः सर्वयन्त्रात्मिकामः महालक्ष्मीमः महाकालिमः नमः भवप्रीतामः भवान्यै नमः भवमोचन्यै नमः आराध्याय नमः दुर्गाध्याय नमः त्रिनेत्राय नमः शूलधाय नमः वीणाकर्धाय नमः चित्राय नमः चन्द्रघण्टाय नमः महातपाय नमः मनसे नमः बुद्धिये नमः अहङ्काराय नमः चित्तरूपाय नमः। ॐ श्रीं चित्त्यमहं सर्वमन्तमये नमः सत्यामहं सत्यानन्दस्वरूपमहं अनन्तामहं भाविन्यमहं सदा गत्यमहं शम्भुपन्नायमहं पतालायमहं पातालावतीमहं।